सौंदर्यलहरी श्लोक 61 ते 70. असौ नासावंशः तुहि न गिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्तः शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायाः तव सुदतिदन्थच्छदरुचेः प्रवक्षे सादृशं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषं काञ्चिकधिया अविश्रान्तं पत्युः गुणगणकथाम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डांश त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विलीयन्ते मातः तव वदनताम्बूलकवलाः विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुहिन गिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपाणाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथक्कारं ब्रूमः तव चुबुकमौप्यम्यरहितं भुजाश्लेषा नित्यं पुरदमयि तु कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वतश्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमा नैव ते मृणालीमृद्वीणां तव भुजलतानां च तसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया।